अद्य भारतीय दर्शनेषु अभ्युदय निःश्रेयसौ इति विषयम् अवलम्ब्य स्वकीयं वक्तव्यं प्रस्तौमि। तत्र वैशेषिकसूत्रे समायाति यतोऽभ्युदय निःश्रेयस सिद्धिः स धर्मः। यस्मात् अभ्युदयस्य सिद्धिर्भवति निःश्रेयसस्य च सिद्धिर्भवति स एव धर्मः। कस्तावत् अभ्युदयः? अभ्युदयः नाम अभितः उदयः, सर्वतो भावेन उदयः अभ्युदयः। न केवलम् एकस्य पक्षस्य उदयः अपितु समग्रस्यैव पक्षस्य उदयः अभ्युदय पदवाच्यः भवति। केवलं यदि भौतिकी समुन्नतिर्भवति परन्तु तेन साकं यदि आध्यात्मिक समुन्नतिर्नास्ति तर्हि सेयं समुन्नतिः अभ्युदय पदवाच्या न भवति। अतएव भारतीय परंपरायां सर्वैरपि दार्शनिकैः चतुर्वर्गस्य माहात्म्यं प्रतिपादितमस्ति। धर्म अर्थ काम मोक्ष नाम्ना चतुर्णां पुरुषार्थानां तत्र केषाञ्चिन् मते मोक्ष पदस्थाने निर्वाणमपि प्रयुज्यते, कैवल्यमपि प्रयुज्यते, परन्तु तत्र केवलं किंचिदेव अंतरं भवति, अन्यथा तु तेषां पर्यायता इव भवति। परन्तु सर्वास्वपि परंपरासु धर्मस्य अर्थस्य कामस्य मोक्षस्य च चर्चा दरीदृश्यते। तत्र तावत् अर्थकामौ पुरुषार्थौ इति एकः दार्शनिकः ब्रवीति। अर्थकामौ पुरुषार्थौ इति वदन् चार्वाकः धर्मस्य मोक्षस्य च पुरुषार्थता न भवति इति प्रतिपादयति। यतोहि अर्थकामौ वस्तुतः अभ्युदय पदवाच्यौ न भवतः, न वा निःश्रेयस पदवाच्यौ भवतः। यतोहि उपनिषत्सु विशेषतः कठोपनिषदि एषा चर्चा समागता विद्यते। तत्र एवं प्रोक्तमस्ति प्रेयश्च श्रेयश्च मनुष्यमेव। तत्र किंचित प्रेयः भवति, किंचित श्रेयः भवति। यत् प्रेयः भवति तद् बन्धनकारी, यत् श्रेयः भवति तन्मोक्षकारी, मोक्ष साधनं भवति। अभ्युदयस्य निःश्रेयसस्य च द्वयोरपि इदमेव महत्त्वं यत् अनयोः मुक्तिकारकत्वं भवति। अभ्युदयार्थं यः प्रवर्तते सः अपि वस्तुतः मोक्षार्थं प्रवर्तते। यस्तु केवलं मोक्षार्थं प्रवर्तते विनैव वैराग्यादिकं विनैव साधन संपत्तिं सः कदाचिदपि तं चरमं पुरुषार्थं नैव अवाप्नोति। सः चरमः पुरुषार्थस्तदानीमेव लब्धो भवति यदा लोकः तथा अधिकारितां संपाद्य
मोक्षं प्राप्तुं प्रयतते, मोक्षार्थं प्रयतते, अन्यथा तु तथा न भवति। अतएव वस्तुतः भारतीया परंपरा पुरुषार्थ समन्वयवादिनी परंपरा। तत्र किरातार्जुनीय नामके ग्रंथे एकत्र दुर्योधनस्य विषये दूतेन एवं अभाषी युधिष्ठिरं प्रति, न बाधतेस्य त्रिगणः परस्परम्, अस्य त्रिगणः परस्परं न बाधते। अर्थात धर्मः अर्थं न बाधते, धर्मः कामं न बाधते, कामः धर्मं न बाधते, कामः अर्थं न बाधते, तथैव अर्थोऽपि धर्मं कामं न बाधते। त्रिगुणस्य विषये कथं मोक्षस्य चर्चा कुतो न तत्र कृता विद्यते। तत्र इदं कारणं नास्ति तावत् मोक्षे सर्वेषाम् अधिकारः, यतो हि मोक्षार्थं वैराग्यम् अपेक्षितं भवति, साधन चतुष्टय संपत्तिरपेक्षिता भवति। अतएव मोक्षार्थं न हि सर्वोऽपि लोकः प्रवर्तते, न तावत् सर्वेषां मुमुक्षा भवति। मोक्षार्थं मुमुक्षुत्वम् अपेक्षितं भवति, मुमुक्षा अपेक्षिता भवति। यदि कश्चन एवं प्रोच्यते भवान् मोक्षार्थं प्रयासं करोतु, तर्हि अनेके जनाः प्रायशः एवमेव वदिष्यन्ति यत् किमर्थं तावत् मोक्षार्थं प्रयासः, कस्तावत् मोक्षस्य उपयोगः, इदं यत्किञ्चिदपि अस्मिन् जीवने लब्धमस्ति तत्सर्वम् एव आकर्षकं, रमणीयं, चित्ताकर्षकं, सति च आनन्ददायकं च विद्यते। तर्हि किमर्थं तावत् एतत् सर्वं परिहाय मोक्षार्थे प्रयासः करणीयः। तथा च प्रोक्तमस्ति चार्वाकेन, त्याज्यं सुखं विषय संगम जन्म पुंसां दुःखोपसृष्टमिति मूर्ख विचारणैः व्रीहीन् जिहासति सितोत्तम तण्डुलाढ्यान् को नाम भोस्तुष कणोपहितान् हितार्थी। कस्तावत् तण्डुलार्थी जनः व्रीहीन् नैव स्वीकुर्यात्, तथैव इदम् अस्मिन् जन्मनि यत् सुखमस्ति तत्सुखं दुःखोपसृष्टमस्ति इति धिया त्याज्यं भवति, तत्परित्याज्यमस्ति इति यः लोकः अवगच्छति, पुनश्च एतत् त्यक्त्वा मोक्षं प्राप्तुं प्रयतते, स तावत् मूर्खः इव भवति इति चार्वाकाः आक्षिपन्ति। वस्तुतस्तु भारतीया परंपरा एवं कामस्य परित्यागार्थं अर्थस्य परित्यागार्थं न ब्रवीति। अतएव धर्मस्यापि उपयोगः, धर्मस्यापि पुरुषार्थता, अर्थस्यापि पुरुषार्थता, कामस्यापि पुरुषार्थता, मोक्षस्यापि पुरुषार्थता। पुरुषार्थता नाम अर्थ्यते इति अर्थः, अर्थः नाम प्रयोजनं, पुरुषस्य प्रयोजनं पुरुषार्थः। यमर्थं प्राप्तुं कश्चन प्रवर्तते, यमर्थं प्राप्तुं लब्धुं कश्चन प्रवर्तते, तदेव भवति प्रयोजनं, स एव भवति पुरुषार्थः। तर्हि यदि अर्थस्य कामस्य च पुरुषार्थता
तर्हि अर्थस्य कामस्य परित्याज्यता न भवति, परन्तु तत्र केवलं नियमः अपेक्षितः, नियमस्तावदपेक्षितः। यदि नियमः तत्र कृतः अस्ति, केन नियमः क्रियते? धर्मेण नियमः, धर्मस्तावन्नियामकः। यदि अर्थः धर्मानुरूप क्रियया, धर्मानुरूप कर्मणा लब्धः भवति, तर्हि स अर्थः पुरुषार्थः। यदि तो धर्म प्रतिकूल क्रियया, धर्म प्रतिकूल कर्मणा अर्थः लब्धः भवति, तर्हि सः अर्थः पुरुषार्थो न भवति। तथैव कामस्यापि पुरुषार्थता तदानीमेव भवति यदा तत्र धर्मानुरूपत्वम् अस्ति। यदि धर्मानुरूपत्वं नास्ति तर्हि तस्य पुरुषार्थता न भवति। अतएव अभ्युदयः, यतोऽभ्युदय निःश्रेयस सिद्धिः सधर्मः इति यत् प्रतिपादितमस्ति, तत्र वस्तुतः अभ्युदयः व्यक्तेः उदयः भवति, विकासः भवति। सोऽयं विकासः तस्य विचारपद्धतौ, सोऽयं विचार विकासः तस्य भवति यदा सः धर्मानुकूलम् आचरणं करोति। यदा तो धर्मानुरूपम् आचरणं न करोति, तदा तस्य अभ्युदयः न भवति। यतो हि धर्मादेव अभ्युदयः, तर्हि धर्मादेव अभ्युदयः लभ्यते, प्राप्तः भवति। पुनश्च निःश्रेयसस्यापि प्राप्तिः धर्मादेव भवति। तत्र यद्यपि एवं प्रोक्तमस्ति यतोऽभ्युदय निःश्रेयस सिद्धिः सधर्मः, परन्तु शास्त्रेषु एवं प्रतिपाद्यते यत् तत्त्वज्ञानान् निःश्रेयसाधिगमः। तर्हि एकत्र तु एवं प्रतिपादितं यत् धर्मात् निःश्रेयसाधिगमः, अपरत्र तु एवं प्रतिपादितं यत् धर्मात् निःश्रेयसाधिगमः न भवति, अपितु ज्ञानान् निःश्रेयसाधिगमः। तथा च एवं प्रदर्शिते तत्र कश्चन विरोधः विद्यते इति प्रति। यदि धर्मान् निःश्रेयसाधिगमः तर्हि तत्र तत्त्वज्ञानस्य कथम् उपयोगः? यदि तत्त्वज्ञानान् निःश्रेयसाधिगमः तर्हि धर्मस्य कुत्र उपयोगः? तत्र एवं समाधानं भवति यत् वस्तुतः यदा सूत्रं न्यायसूत्रे एवं प्रतिपादितमस्ति, तत्र व्याख्यायाम् उद्योतकरेण न्यायवार्तिके एवं प्रतिपादितमस्ति निःश्रेयसं च यथा विद्यं वेदितव्यम्। निःश्रेयसं तावत् एकविधमेव न भवति, अपितु बहुविधं भवति निःश्रेयसं। यथा विद्यम्, यथा विद्या तदनुसारमेव निःश्रेयसम्। तर्हि पश्यतु, यदि तत्र चातुर्विध्यं प्रतिपादितमस्ति विद्यायाः, आन्वीक्षिकी त्रयी वार्ता दण्डनीतिश्च शाश्वती। आन्वीक्षिकी एका विद्या भवति, एका विद्या त्रयी भवति, एका विद्या वार्ता भवति, अथ च दण्डनीतिः एका विद्या भवति। तत्र एतासु चतुस्रिषु विद्यासु सर्वाण्यपि विद्यास्थानानि संगृहीतानि भवन्ति। यतो हि तत्र त्रये इति यत् प्रोक्तमस्ति, त्रय्यामेव तत्र 18 विद्यास्थानानां परिग्रहः। यद्यपि एवं प्रष्टुं शक्यं यत्
यदि त्रय्यामेव अष्टादश विद्यास्थानानां परिग्रहः भवति तर्हि तत्र अष्टादशसु विद्यास्थानेषु न्यायविस्तर इति पदेन न्यायशास्त्रमपि सङ्गृहीतमस्ति। पुनस्तर्हि किमर्थम् आन्वीक्षिक्याः परिगणनं पृथक्तया क्रियते? तत्र वस्तुतः एवमस्ति, मनुना आन्वीक्षिक्यामेव मनुना त्रय्यामेव आन्वीक्षिक्याः परिगणनं कृतम्। अतएव आन्वीक्षिक्याः न्यायस्य उपांगता भवति इति प्रतिपाद्यते। अन्ये तावत् दार्शनिकाः विशेषतः कौटिल्यः न्यायस्य केवलम् उपांगतामेव न स्वीकरोति, अपितु न्यायस्य पृथक्त्वमपि स्वीकरोति। कथं पृथक्ता? तत्र एवम् अवगन्तव्यम्, यथा न्यायशास्त्रेषु 16 तत्त्वानि परिगृहीतानि सन्ति, तेषां सर्वेषामपि तत्त्वानां केवलं प्रमेये एव अन्तर्भावः भवितुमर्हति। किं वा प्रमाण प्रमेयोरन्तर्भावः भवितुमर्हति, परन्तु अन्येषां पृथक् गणनमपि कृतमस्ति। तत्र पृथक् गणनस्य किमपि प्रयोजनमस्ति, तत् प्रयोजनं मनसि निधाय पृथक्तया तेषां परिगणनं। तथैव अत्र पृथक्तया परिगणनं कृतमस्ति आन्वीक्षिक्याः, यतोहि आन्वीक्षिकी इयं सर्वत्रापि उपयोगिनी भवति। सेयमान्वीक्षिकी उपयोगिनी भवति वार्तायामपि, दण्डनीतावपि, निग्रहानुग्रहादौ अपि उपयोगिनी भवति। पुनश्च तस्याः उपयोगः स्वातन्त्र्येणापि विद्यते। अतएव सेयमान्वीक्षिकी तत्रापि अन्तर्भूता भवति, अतएव आन्वीक्षिकी पृथक् परिगणिता। अस्तु, एतासां विद्यानां निःश्रेयसः भिन्नः भिन्नः। तर्हि भिन्नः भिन्नः निःश्रेयसः। तर्हि भिन्न भिन्नतया निःश्रेयसानां स्वीकृतिः भवति। तर्हि पश्यतु कथं भिन्नतया। यथा कृषिं करोति यदि कश्चन, तर्हि कृषिकरणद्वारापि कश्चन निःश्रेयसः सिद्धः भवति। सोऽयं निःश्रेयसः कृषिकरणद्वारा यदा सिद्धः भवति, कीदृशः निःश्रेयसस्तत्र भवति? तत्र कृषिणा तत्र वस्तुतः समुचित धनप्राप्ति, धान्यप्राप्तिः, फलादीनां लब्धिः एव निःश्रेयसः। तथैव वार्तायां व्यापारेषु कश्चन निःश्रेयसः सिद्धः भवति। सोऽयं निःश्रेयसः कया रीत्या लब्धः भवति? तत्र धनादिलाभः एव तत्र निःश्रेयसः। पुनश्च एषः निःश्रेयसः अन्यत्रापि, परन्तु एकः भवति चरमनिःश्रेयसः। सोऽयं चरमनिःश्रेयसः मोक्षपदवाच्यः भवति। मोक्षस्य लब्धिः कथं, कया रीत्या मोक्षस्य प्राप्तिर्भवति, तदर्थं दर्शनानां प्रयासः विद्यते। दार्शनिकाः मोक्षार्थं का रीतिः अवगन्तव्या इति ते प्रतिपादयन्ति। तथा च अभ्युदय निःश्रेयसौ यदा एवं प्रोच्यते, अभ्युदयश्च निःश्रेयसश्च, तस्य लोकेपि महान् उपकारः भवति, लोकेपि तस्य महान् उपयोगः। लोकस्तावत् अभ्युदय निःश्रेयसद्वारा, अभ्युदयेन
निःश्रेयसेन च उपकृतः भवति। तत्र यद्यपि निःश्रेयसस्य स्वरूपं यथा दर्शनं भिद्यते, केचन तावत् नैयायिकाः तदत्यन्त विमोक्षोपवर्गः इति वदन्तः दुःखस्य आत्यन्तिकीं निवृत्तिमेव मोक्ष पदेन अवगच्छन्ति। केचन तावत् सांख्यमतानुयायिनः ते कैवल्यमेव मोक्षं भवति, कैवल्यमेव अपवर्गः, कैवल्यमेव निश्चरमः पुरुषार्थः इति वदन्ति। तथैव बौद्धदार्शनिकाः अपि निर्वाणमेव चरमः पुरुषार्थः इति वदन्ति। तत्र निर्वाणस्य का स्थितिः एतस्मिन् विषयेपि काचित् चर्चा कर्तव्या। यतोहि तत्रापि विद्यते कश्चन मतभेदः। कस्तावत् निर्वाणपदार्थ, तत्र ते बौद्धाः ये निर्वाणमेव पुरुषार्थः विद्यते, चरम पुरुषार्थः, तेषामपि निर्वाण विषये सौत्रान्तिकानां, वैभाषिकानां, विज्ञानवादिनां पुनश्च शून्यवादिनां मतभिन्नता। तत्र प्रायशः द्वैविध्यं तु सर्वथा विद्यते एव इति अवगन्तव्यम्। यतोहि निर्वाणमिति कथनेन किं तत्र निर्वाणानन्तरं किमपि अवशिष्टं भवति न वा इति प्रश्नः समायाति। तत्र वैभाषिक सौत्रान्तिक मतानुसारं किमपि तत्र अवशिष्टं भवति इति न वक्तुं शक्यते। यतोहि सर्वे भावाः प्रतीत्य समुत्पन्नाः सन्ति, विनष्टाः भवन्ति। अतः एव सर्वमपि क्षणिकम् अस्ति। यदि सर्वमपि क्षणिकम् अस्ति, किमपि एतादृशं नास्ति यत् स्थायी भवेत्, तर्हि निर्वाणानन्तरमपि किमपि तत्र न विद्यते इति वैभाषिक सौत्रान्तिकयोः अभिप्रायः। शून्यवादिनस्तावत् एवं वदन्ति यत् निर्वाणस्य वस्तुतः संसारात् कश्चन विशेषः नास्ति, निर्वाण संसारयोः कश्चन भेदः नास्ति, द्वयोः समानरूपता। परन्तु तत्र यः तावत् मिथ्यादृष्टि संपन्नः उच्यते, मिथ्यादिष्टि, यस्तावत् मिथ्यादृष्टि संपन्नः, तदर्थं यः संसारः, यस्तावत् तत्त्वदृष्टि संपन्नः, तदर्थम् इदमेव निर्वाणम्। अतएव इदं निर्वाणं यदस्ति तन्निर्वाणं किमपि अन्य देशिकं पुनश्च किमपि पारलौकिकं भवति इति ते शून्यवादिनः नैव स्वीकुर्वन्ति। तथैव ये तावत् विज्ञानवादिनो वेदान्त बौद्धाः, तेषामपि प्रायशः तादृगेव मतमस्ति। तर्हि इदं निर्वाणं यदस्ति तन्निर्वाणं सर्वत्र एकं साम्यं सर्वत्र विद्यते। तद् न्यायदर्शनस्य मोक्षस्वरूपं भवेत्, किं वा तत्र वैशेषिकदर्शनस्य मोक्षस्वरूपं भवेत्, किं वा अद्वैति वेदान्तिनां मोक्षस्वरूपं भवेत्, किं वा बौद्धानां जैनानां भवेत्, तत्र सर्वत्रापि इदं समानमस्ति। यत् तत्र कश्चन दुःखानुभवः न भवति, दुःखं नैवानुभूयते। तत्र सर्वोऽपि लोकः तत्र दुःखरहितो भवति।
दुःखरहितत्वात् एव तस्य उद्देश्यता इति नैयायिकाः। वेदान्तिनस्तावदेवं वदन्ति यत् केवलं दुःखरहितत्वादेव तस्य उद्देश्यता भवति इति न, अपि तु तदेव महदिदं प्रमोदस्थानं भवति। यतो हि एवं प्रोच्यते, ब्रह्मानंद आनंदवल्याम एवं प्रतिपादितमस्ति, तत्र काष्ठाभेदः प्रदर्शितः अस्ति, तत्र तत्र कश्चन काष्ठाभेदः नास्ति, तस्मात् अधिकतरः कुत्रचित् आनन्दः न भवति इति धिया एवं तत्र प्रतिपाद्यते। परन्तु इदं तु अवगन्तव्यं यत् वस्तुतः तदपि आनन्दं लौकिक सुखमिव न भवति। अतएव अद्वैत सिद्धौ मधुसूदन सरस्वती महोदयैः सच्चिदानंद पदे सत्पदस्य चित्पदस्य आनंद पदस्य च अनया रीत्या अर्थः निर्धारितः। यः सत् नाम तत् असत् न भवति, चित् नाम तत् अचित् न भवति, आनन्दमिति तत् निरानन्दं न भवति इति रीत्या सच्चिदानंद पदस्य तत्र व्यावृत्तिः व्याख्यानं प्रतिपादितमस्ति मधुसूदन सरस्वती महोदय। तर्हि अनेन इदं तु स्पष्टं भवति यत् कीदृशमपि मोक्षस्वरूपं निर्वाणस्वरूपं वा कैवल्यस्वरूपं वा स्वीकृतं भवेत्, तत्सर्वं वस्तुतः लौकिक दुःख विरहितमेव स्वीकृतम्। अथ च तत्र लौकिकं सुखमपि विद्यते इति न वक्तुं शक्यते। ये तावत् केचन वेदान्तिनः परवर्तिनः वेदान्तिनः, वेदान्तिनाम् अनेके संप्रदायाः परकाले समागताः सन्ति, स्वामिनारायण संप्रदायः, अथ च ततः प्राक्तनः भवति शुद्धाद्वैत संप्रदायः। ये तावत् तत्र मोक्षेऽपि स्तरभेदं स्वीकुर्वन्ति, सायुज्ये सालोक्य इत्यादि रीत्या, तेषां नये तत्र दुःख सुखमपि भवति, भवतु नाम, परन्तु तत्सुखमपि लौकिकं सुखम् इव न भवति, अपि तु तत् सर्वमपि किमपि अलौकिकं सुखं भवति इति तत्र अभिप्रायः। वस्तुतस्तु सर्वोऽपि लोकः पुरुषार्थ साधनाय, अतएव प्रमाण न्यायबिंदु प्रकरण नामके ग्रंथे, न्यायबिंदु प्रकरण नामके ग्रंथे धर्मकीर्तिना एवं प्रोक्तमस्ति, सम्यक् ज्ञान पूर्विका सर्व पुरुषार्थ सिद्धिरिति तद्व्युत्पाद्यते। सर्वापि पुरुषार्थ सिद्धिः सम्यक् ज्ञान पूर्विका। तत्र इदं तावत् अवगन्तव्यम्, अयं तावत् विशेषः भारतीयायाः संस्कृतेः, यदत्र चरम पुरुषार्थ साधनं ज्ञानं भवति इति स्वीकृतमस्ति। केनचित् उपासनेन कयाचित् भक्त्या पूजया वा चरम पुरुषार्थस्य सिद्धिर्भवति इति न वयं ब्रूमः। यत्रापि भक्त्या चरम पुरुषार्थः सिद्ध्यति इति प्रतिपाद्यते, तत्रापि वस्तुतः इदम् अवगन्तव्यं भवति यत् तत्र भक्तिरपि ज्ञानेन एकभावापन्ना, तया भक्त्या एव लोकः चरम पुरुषार्थं मोक्षं प्राप्तुं शक्नोति। अन्यत्र एवं प्रतिपाद्यते, एवं क्रियते चेत् तर्हि फलं लब्धं, तत्र एवं क्रियते चेत् तर्हि अस्य इदं फलं भवति। एतत् सर्वं यदुच्यते तत्सर्वं वस्तुतः धर्मान्तर्गतं, परन्तु तन्मोक्षार्थं न भवति। तर्हि अत्र अभ्युदयस्य विषये अयं सोऽयम् अभ्युदयः कथं कार्यं भवेत्, कया पद्धत्या वा। इदानीं तावत्
एवं समागतमस्ति, वैज्ञानिक पद्धत्या एवं आयाति, यत् आंग्ल भाषायाम् एवं प्रोच्यते सर्वाइवल ऑफ द फिटेस्ट। यस्तावत् शक्ति संपन्नः स एव जीवति। यदि शक्ति संपन्नः एव जीवति, जीवनं तु सर्वेषां प्रियतमं सति चैवं जीवनार्थं शक्ति संपन्नता अपेक्षिता, तर्हि तत्र सहयोगस्य का अपेक्षा? पुनश्च यया कयाचिदपि पद्धत्या यदि कश्चन जीवति चेत् तर्हि का समस्या? तत्र का समस्या भवेत्? एतत् सर्वं सम्यक्तया युक्तिसंगतरीत्या नैव पुरस्तात्। यतोहि अन्ततस्तु तत्र इदमेव समायाति यत् सर्वोऽपि लोकः स्वकीय जीवन यापनार्थं यत् किमपि कर्तुं समर्थः सः कुर्यात्। तत्र काचित् समस्या नास्ति, कश्चन नियमः नास्ति। एषः यः सिद्धान्तः आगच्छति तं सिद्धान्तं भारतीय दार्शनिकास्तथा न स्वीकुर्वन्ति। केवलं चार्वाक एव तं सिद्धान्तं कर्तुं प्रवर्तते। अन्ये तु दार्शनिकाः तं एतं सिद्धान्तं नैव स्वीकुर्वन्ति। कुतस्तावत् वस्तुतः एवमस्ति दार्शनिकानाम् अभिमतं यत् वस्तुतः केवलं संघर्षेण विकासो न भवति, केवलं संघर्षेण अभ्युदय सिद्धिर्न भवति, अपितु तत्र एकस्य यः अभ्युदयः सः अन्यस्यापि अभ्युदयो। यदि केवलम् अर्थकामावेव पुरुषार्थौ स्तः तर्हि एकस्य यः अभ्युदयः योऽभ्युदयः सः अन्यस्यापि अभ्युदयः भवेत् इति निश्चितं नास्ति। अतः एव तत्र संघर्षस्य संभावना सर्वदा। यन् मम हितसाधन नाम यन् मम इष्टमस्ति, यदि तदेव कस्यचित् अन्यस्यापि इष्टमस्ति तर्हि तत् प्राप्तुं ममापि प्रयासः भविष्यति, अन्यस्यापि प्रयासः भविष्यति। सर्वोऽपि लोकः तदर्थं प्रवर्तेत। पुनश्च कया पद्धत्या सः अर्थः प्राप्तव्यः भवेत् तत्र किञ्चित् निर्धारकं नास्ति। कश्चन निर्धारकः तत्र नास्ति यत् कया पद्धत्या सः अर्थः लब्धव्यः प्राप्तव्यः। येन केनचिदपि प्रकारेण यदि सः अर्थः लब्धः भवति चेत् तर्हि तदपि सम्यक् इति आयाति। अतः एव एवमुच्यते यत् धर्मानुरूपौ अर्थकामौ स्याताम्। पुनश्च मोक्षस्तु सर्वदापि धर्मानुरूप एव भवति। कथं? यतोहि यदि धर्मानुरूपता नास्ति, यदि धर्मं नानुसरति कश्चन तर्हि सः मोक्षं नैव प्राप्नुयात्। सः मोक्षं तदानीमेव प्राप्तुमर्हति यदि धर्मः तत्र विद्यते। धर्मं यतोहि तत्र एवं स्वीक्रियते यत् सर्वेषामेव कृते अहिंसा सत्यास्तेय ब्रह्मचर्य अपरिग्रहादीनाम् अनुपालनम्। यतोहि यथा पश्यतु इमं एते पञ्च तावत् सर्वैरपि स्वीकृताः सन्ति। नैयायिकैरपि, बौद्धैरपि, मीमांसकैरपि, सांख्यैरपि, जैनैरपि सर्वैरपि एते पञ्च स्वीकृताः सन्ति। अहिंसा, सत्यम्, अस्तेयं, ब्रह्मचर्यम्, अपरिग्रहः। अन्यथा तु यदा तस्य
एतेषां यमानां नियमानां च परिपालनं नैव क्रियते तदा मोक्षमार्गे प्रयासः सफलो न भवति। तर्हि मोक्षार्थं प्रवृत्तिः या भवति सा मोक्षार्थं जायमाना प्रवृत्तिः तदानीमेव सफलताम् अधिगच्छति यदा तत्र एतस्य क्रमस्य उपयोगः। अयं तावत् वस्तुतः क्रमः विद्यते, एषः क्रमः। अतएव अभ्युदयः तत्र यदि एवं निर्धारितमस्ति तर्हि तेन क्रमेणैव यदि लभ्यते चेत् तदानीमेव सर्वथा हितप्राप्तिर्भवति, अभ्युदयः भवति, अन्यथा तु अभ्युदयो न भवति। अभ्युदयो न भवति चेत् तर्हि निःश्रेयसस्यापि लब्धिर्न भवेत्। अतएव अभ्युदयः एकस्य यः अभ्युदयः सः अभ्युदयः अन्यस्य बाधको न भवेत् इति मनसि निधाय प्रयासः कर्तव्यः। तथा च यस्तावदपि लोकः यदि अहिंसा यदि उच्यते चेत् हिंसया यदि कश्चन लाभम् अर्जयति किं वा यदि स्तेयेन लाभम् अर्जयति असत्येन लाभम् अर्जयति तर्हि पश्यतु अर्थोपार्जनं तु सः करोति परन्तु इदमर्थोपार्जनं वस्तुतः अर्थपुरुषार्थो न। कथम अर्थपुरुषार्थो न भवति यतोहि अयं तावत् अर्थः अनर्थः भवति, कालान्तरे दुःखदायकः, परिणामे दुःखप्रदः, परिणामे तावत् दुःखप्रदः भवति। यतोहि यदपि कश्चन किंचिदपि करोति सदाचरणं करोति असदाचरणं वा करोति तस्य किमपि फलं भवति। तत्फलं यद्यस्मिन् जन्मनि नैव लब्धं तर्हि तस्य कर्मणः फलम् आगामिनि जन्मनि लप्स्यते। अतएव एषः सिद्धान्तः सर्वैरपि नैयायिकैः सर्वैरपि दार्शनिकैः स्वीकृतः। तदुच्यते इदं तु अपरं वैशिष्ट्यं, ये दार्शनिकाः आत्मानं नैव स्वीकुर्वन्ति तेपि पुनर्जन्म स्वीकुर्वन्ति। यथा बौद्धास्तावत् आत्मानं नैव स्वीकुर्वन्ति परन्तु पुनर्जन्म ते बौद्धाः अपि स्वीकुर्वन्ति। किमर्थं तावत्? अतएव एतन्नियमं कर्तुं यत् एकस्य योऽभ्युदयः सः अन्यस्य अनभ्युदयो न भवति। अतएव परस्परं सहयोगे परस्परम् उपकारेण सर्वोऽपि लोकः अभ्युदयं यथा मोक्षार्थमपि कस्यचन साहाय्यम् अपेक्षितं, कश्चन गुरुः अपेक्षितः, यस्तावद् उपदिशति तदनुसारम् अभ्यासात् लोकः मोक्षम् अधिगच्छति। तथैव अस्मिन्नपि संसारे यः कश्चिदपि अर्थोपार्जनाय धर्मोपार्जनाय प्रयतते सः सर्वोऽपि लोकः परस्पराविरोधी नैव। यतोहि एकस्य यः पुरुषार्थः एकस्य यः अभ्युदयः सः अभ्युदयः अन्यस्य कृते अनभ्युदयो न। अतएव तथा व्यवस्थया भाव्यते। तत्र इदं कर्तव्यं यत् व्यवस्था तादृशी भवेत् यस्यां व्यवस्थायां सर्वेषामपि परस्परं प्रतिरोधः परस्परं प्रतिस्पर्धा तथा न भवेत्, ईर्ष्या तथा न भवेत्। अपितु पुनश्च ये तावल्लोकाः
प्रवर्तन्ते स्वहित साधनाय यदि ते इदं स्वीकुर्वन्ति यत् अन्येन यत् किमपि अवाप्तमस्ति। यतोहि पश्यतु संसारे इदं वैचित्र्यमस्ति। दश छात्राः प्रयतन्ते पठन्ति, कदाचित् एवं भवति एकः छात्रः अत्यन्तं श्रमं करोति, विदधाति, अन्यस्तु तथा श्रमं न विदधाति। परन्तु यः तथा श्रमं न विदधाति सः स्वल्पेनैव श्रमेण कदाचित् सफलो भवति। अन्यस्तु अत्यन्तं श्रमं विधाय अपि तथा सफलतां नैव अवाप्नोति। इदं दृष्ट्वा किं भवति, मनसि उदासीनता, अवसादस्य प्रादुर्भावः। लोकस्तावत् मार्गान्तरान्वेषणे प्रवृत्तः भवति। तथा च सामाजिकी मर्यादा अपि स्खलिता भवति। लोकस्तावत् हिंसायाम्, असत्य भाषणे पुनश्च स्ते तत्र प्रवर्तते। एवं भवति चेत् तर्हि एका प्रक्रिया, विपरीता प्रक्रिया आरब्धा भवति। तया प्रक्रियया सर्वमपि असमञ्जसं, तथा च एकस्य योऽभ्युदयः सः अन्यस्य पराजयः भवति, अन्यस्य हानये भवति। एतत् मा भवति। तया रीत्या विचाराय एवं दार्शनिकैः विचाराः प्रतिपादिताः। यदि तया रीत्या विचार्यते चेत् लोकस्तावत् तथा आचरणं विदधाति, तर्हि सर्वोऽपि लोकः स्वकीयम् उद्देश्यं प्राप्तुं समर्थः भवति। सोऽयम् अभ्युदयः निःश्रेयसस्य लब्धः भवति। तथा च क्रमशः अभ्युदयः लब्धः भवति नाम तेन अर्थकामयोरपि प्राप्ते। अर्थोपि लब्धः भवति, कामस्यापि तृप्तिर्भवति। यतोहि कामस्य अनुशासनमपेक्षितम्, अर्थस्यापि अनुशासनमपेक्षितं भवति। एवं न स्यात्, यतोहि तत्र प्रोच्यते बहुत्र यदि कश्चन बहुधनं, एवं पश्यतु कठोपनिषदि एवं प्रतिपादितमस्ति। तत्र यदा नचिकेता पृच्छति यत् मां मह्यं मृत्योः रहस्यं वदतु, तदा यमेन एवं प्रोक्तं, पश्यतु तत्र यः मृत्योः देवता तस्य नाम यम इति। संयमनो यमः, सः यमः वस्तुतः संयमनः। यमयति लोकान्, सम्यक् यमयति लोकान् सः यमः। तर्हि मृत्यो भयं यद्भवति कदाचित् एवं लोके दृश्यते। मृत्योर्भयमासाद्य अनेके लोकाः सदाचारिणो भवन्ति। तर्हि यदा नचिकेता यमं पृच्छति मृत्योर्रहस्यं ब्रूहि मां मह्यं, तर्हि यमः वदति एतत् स्वीकरोति, राज्यं ददामि, पशून् ददामि, एतत् सर्वमपि ददामि, सेवकान् ददामि, इदं रहस्यं मा पृच्छ। तर्हि सः वदति एवं एतत् सर्वमपि तवैव, यतोहि मृत्योः रहस्यमेव ज्ञातम्। यतोहि यदि मृत्योः रहस्यं नैव ज्ञातं तर्हि किमपि भवतु मम पार्श्वे सर्वमपि भवतः एव भवति, मृत्योरेव भवति, मम किमपि न भवति। अतएव मृत्योः रहस्यं ज्ञातव्यं, प्राप्तव्यं। तदर्थं च
यदि मृत्योः रहस्यं लब्धं चेत् तर्हि मोक्ष सिद्धिः, मोक्ष प्राप्तिर्भवति। तर्हि अनया रीत्या तत्र यद् विवेचनम् आगतमस्ति तस्यापि अयमेव अभिप्रायः भवति यत् अभ्युदय साधनार्थं मोक्ष साधनार्थं यः प्रवर्तते तस्य कृते वस्तुतः कश्चन अपि परकीयो न भवति। सर्वोपि यथा पश्यतु कश्चनापि स्वकीयो न भवति, कश्चनापि परकीयो न भवति। इदं तावत् विचित्रा स्थितिः इयं तावत् भवति। बौद्धाः वदन्ति एवं कर्तव्यं कश्चनापि स्वकीयो नास्ति। आत्मैव नास्ति स्वकीयः कथं भवेत्? यदि आत्मैव नास्ति तर्हि आत्मीयः कथं भवेत्? आत्मनः अभावे आत्मीयो न भवितुमर्हति कश्चन। अतएव ते बौद्धाः एवं रीत्या कश्चनापि स्वकीयो नास्ति। यतोहि यदि स्वकीयः अस्ति इति स्वीक्रियते चेत् तर्हि तदनुसारं रागद्वेषौ भवति। यदात्मीयमस्ति तदर्थं रागः भवति, यः न यदि कश्चन आत्मीयः नास्ति तदर्थं द्वेषो भवति। तथैव परकीयस्य विषयेपि यदि कश्चन परकीयः अस्ति तर्हि तत्र द्वेषः कर्तव्यः भवति। तर्हि बौद्धास्तावत् आत्मभावं विलयन्तः कुत्रचिदपि आत्मबुद्धिर्नास्ति चेत् तर्हि तत्र आग्रहः न भवति, तत्र कुत्रचिदपि रागो न भवति, रागाभावे द्वेषोऽपि न भवति, सर्वत्र समदृष्टिर्। तथैव यदि न्यायरीत्या वेदान्तरीत्या वा प्रयासः क्रियते तत्र एवं भवति। कुत्रचिदपि परकीय दृष्टिर्न भवति, सर्वोऽपि लोकः समानः भवति। यदि सर्वोऽपि लोकः समानः, परकीयः कश्चन नास्ति, सर्वोऽपि एक एव विद्यते, आत्मीयः एव भवति, तर्हि कुत्र द्वेषः कर्तव्यः? कुत्रचिदपि द्वेषः न कर्तव्यः। अतएव यः कस्यचिदपि अभ्युदय साधना अभ्युदयः भवति, कस्यचिदपि यद् अभ्युदय साधनं भवति तत् सर्वथापि अन्यस्य अभ्युदय निवर्तकं न भवति। अनैव रीत्या सर्वत्रापि अभ्युदयस्य निःश्रेयसस्य च साधनम् आवश्यकमस्ति। तथैव दृष्टिम् अवधार्य मनसि निधाय लोकैः प्रयासः कर्तव्यः। अतएव सर्वाण्यपि दर्शनानि प्रायशः समानयैव रीत्या प्रचलन्ति, समानामेव आचारपद्धतिं प्रतिपादयन्ति। तत्र भवतु नाम कश्चन भेदः, परन्तु तत्र उद्देश्यरीत्या कः मार्गः तत्र गच्छति। सर्वेषां प्रति करुणा आवश्यकी भवति, सर्वेषां प्रति प्रेम आवश्यकं भवति, स्नेहः आवश्यकः भवति। तर्हि एतत् सर्वमपि द्वेषः मा भूत् मा विद्विषावहि। तत्र एवं एषा या प्रार्थना क्रियते, मा विद्विषावहि। केनचिदपि कश्चन द्वेषः नैव कर्तव्यः। तर्हि तथैव तदानीमेव चरमः पुरुषार्थः सिद्धः भवति। तस्य साधनं यद् भवति, धर्मः अभ्युदयः यस्मात् भवति, तत्रापि वस्तुतः एषा एव पद्धतिः स्वीकर्तव्या। इमामेव पद्धतिं स्वीकृत्य अभ्युदयस्य निःश्रेयसस्य च साधनं कर्तुं शक्यम् इत्येतदेव उक्त्वा अहं विरमामि। सर्वेभ्यो धन्यवादाः। भवद्भिः सर्वैः मम भाषणं श्रुतं, यत् किमपि मया अवगतं तत् मया अत्र प्रतिपादितं। यदि केचन दोषाः सन्ति ते चेत् तर्हि ते क्षन्तव्याः। नमो नमः।